शारीरिकमीमांसा शास्त्रस्य विषये ग्रन्थमधिकृत्य किञ्चित् वक्तुम् अत्र अवकाशः प्रदत्तः। ब्रह्ममीमांसा शास्त्रस्य विषये वक्तव्यमिति चेत् समग्रस्य वैदिकवाङ्मयस्य तत्र सारभूतत्वेन निरूपणम् इति। विदितमेव सर्वेषां विदुषां यत् ब्रह्ममीमांसाशास्त्रम् उत्तरमीमांसाशास्त्रम् इति च प्रसिद्धं यत् ब्रह्ममीमांसाशास्त्रं शारीरिकमीमांसाशास्त्रं तत् अध्यायचतुष्टयात्मकम् इति। तत्र प्रथमः अध्यायः समन्वयाध्यायः इति, द्वितीयः अविरोधाध्यायः, तृतीयः साधनाध्यायः, चतुर्थः फलाध्यायः इति। समन्वयाध्याये तावत् परब्रह्मणि एव सर्वेषां वैदिकवाक्यानां पदानां च समन्वयः भवति इति आशयः। अविरोधाध्याये च ब्रह्मणि दोषाः न वर्तन्ते, अपि च वेदव्यतिरिक्तमतानां विमर्शश्च क्रियते। तत्र अधिकरणरचना तु भाष्यकारानुसारेण तत्र भिद्यते इति वयं जानीमः। एतद् ग्रन्थः कर्तुः आशयरीत्या तत्र ग्रन्थबद्धान् सर्वप्रथमं तावत् त्रयोदशे प्रकरणे ये तत्र मधुसूदनवर्यैः पंडित मधुसूदन महाभागैः सर्वप्रथमं मीमांसायां तु विषयः इति ज्ञायते वा, यतोहि इति प्रथमसूत्रे एव विषयनिरूपणं। तदनन्तरं तस्य लक्षणमपि अभिहितं जन्माद्यस्य यथा इति। तस्मिन् विषये ग्रन्थकर्ता तु एवं रीत्या अभिप्रेति, ब्रह्मशब्देन च तत्र आत्मा अभिप्रेतः इति। ब्रह्मशब्दस्य कः अर्थः इति चेत् आत्मा एव इति ग्रन्थकर्तुः आशयः। तत्र च एवं रीत्या निरूपणं करोति, यतो वानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्ति अभिशंसन्ति तद् ब्रह्म इत्यत्र जगत्कारणत्वं ब्रह्मणः अभिहितं। जन्माद्यस्य यतः इति सूत्रे च स्पष्टतया तत्र तस्य अवलोकनेन ज्ञायते, यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति इति एतद् उपनिषद्वाक्यमनुसृत्यैव तत् सूत्रमपि लिखितम् इति। तत्र जन्मादि देशः वर्तते, अत्रापि यतो वा इमानि भूतानि जायन्ते जीवन्ति जातानि जीवन्ति इति निर्देशः अस्ति इति। अतः अत्र तद् ब्रह्म इति निर्देशात् ब्रह्मणः एव तस्य लक्षणं, तत् लक्षणमस्ति जगज्जन्मादि इति अभिधीयते। अत्र आत्मशब्दस्य कः अर्थः इति उत्तर प्रपञ्चनं कृतं ग्रन्थकृता सर्वत्र तावत् शारीरिकशास्त्री क्रियते अस्ति, परन्तु तत्र सर्वप्रथमं तावत् स्तरद्वयं निर्गुणः इति एतदुपरि च विचारः स्यात्, परन्तु तत्र आत्मद्विविधः इति सर्वप्रथमं तावत् विभागं करोति ग्रन्थकर्ता। निर्गुणः सगुणः इति। निर्गुणः आत्मा इत्यर्थः आशयः इति चेत् ग्रन्थकर्ता एवं रीत्या वदति, आश्रितधर्मपरिग्रहान् निर्धर्मको निर्गुणः इति। तत्र आश्रितधर्मपरिग्रहः निर्धर्मकः भवति, तदा तु निर्गुणः आत्मा इति कथ्यते इति आशयः ग्रन्थकर्तुः। सः आशयः इत्यत्र उत्तरत्रापि तस्य प्रपञ्चनमस्ति। आत्मनि निर्धर्मकत्वं भवति। कुतः निर्धर्मकत्वम् इति चेत् तत्र श्वेताश्वरोपनिषदि अस्ति, एको देवः सर्वभूतेषु गूढः सर्वव्यापी सर्वभूतान्तरात्मा कर्माध्यक्षः सर्वभूतादिवासः साक्षी चेता केवलो निर्गुणश्च इति उल्लेखः वर्तते।
तत्र निर्गुणत्वं नाम आश्रितधर्म अपरिग्रहात्मकत्वं नाम आधेयधर्माः न वर्तन्ते इति आशयः। यतोहि कुतः एवं रीत्या उक्तमस्ति इति चेत् उत्तरत्र स्पष्टीकरोति ग्रन्थकर्ता। सत्यं ज्ञानमनन्तं ब्रह्म इत्यपि अस्ति वाक्यम् उपनिषद्वाक्यं, परन्तु तत्र सत्यं ज्ञानत्वं वा अनन्तत्वं वा न परब्रह्म आत्मा सत्यत्वमिति आश्रितधर्मः न, किन्तु कीदृशः स तु स्वरूपं सत्यत्वं तावत् आत्मनः स्वरूपमेव। आत्मनि आत्मातिरिक्ततया सत्यत्वम् इति कश्चित् आधेयधर्मः आश्रितधर्मः नास्ति। एवमेव ज्ञानत्वं तत्र स्वभावः आत्मनः, न तु तत्र ज्ञानत्वम् आश्रितधर्मः। अनन्तत्वं च आश्रितधर्मः न भवति, किन्तु धर्मः एव आश्रितधर्म अपरिग्रहात् आश्रितधर्मः न वर्तते इति धिया निर्धर्मकत्वं वक्तव्यम् आत्मनः। तर्हि सगुणः अपि आत्मा भवति वा इति चेत् सर्वधर्मोपपन्नः सगुणः इति अथ सर्वधर्मोपपन्नः इति ग्रन्थकर्ता वदति। तत्र सर्वधर्मोपेतत्वं वर्तते चेत् आत्मनि सगुणत्वम् इति। कथम् एकस्यैव आत्मनः एवं रीत्या वैजात्यं शक्यते इति उत्तरत्र वदति। निर्गुणत्वं तावत् आश्रितधर्माभावेन, परन्तु उपाधिबलात् वा मायावच्छिन्नत्वेन वा बलोपेतत्वेन वा आत्मनः सगुणत्वमपि घटते इति ग्रन्थकर्तुः आशयः। कथमेतत् इति स्पष्टीकरोति। यथा तत्र उपाधिः वर्तते चेत् वेदान्तग्रन्थेषु एषः दृष्टान्तः बहुत्र दृष्टः, विशिष्य तत्र अद्वैतवेदान्तदर्शने एषः दृष्टान्तः दत्तः। महाकाशः एकः एव, अपरिच्छिन्नाकाशः इति कथ्यते। परन्तु यदा तत्र भित्तिनिर्माणं मठनिर्माणं क्रियते, घटस्य निर्माणं क्रियते इति चेत् घटावच्छिन्न आकाशः इति परिमितः आकाशः व्यवहृतः भवति। एवमेव मठाकाशः इत्यपि व्यवहारयोग्यः कश्चिदाकाशः तत्र ज्ञायते। तत्र यद्यपि अनन्तस्य आकाशस्य अपरिच्छिन्नस्य निरवच्छिन्नत्वमेव देशतः कालतः, परन्तु घटावच्छिन्नत्वेन मठावच्छिन्नत्वेन तस्य परिच्छिन्नत्वमपि व्यवहारयोग्यं भवति। तद्वदत्र आश्रितधर्म अपरिग्रहात् आत्मनः निर्गुणत्वं, परन्तु सर्वधर्मोपपन्नत्वेन सगुणत्वमपि भवति इति तत्र वदति। अपि च परमात्मा इति कथ्यते। तत्र निर्विशेषः परात्परः पुरुषश्चेति तत्र निर्विशेषः परात्परः पुरुषः चेति त्रयोमी निर्गुणाः आत्मनः इति निर्देशः क्रियते। आत्मनः परात्परत्वमपि अस्ति, पुरुषत्वमपि अस्ति। एतत् सर्वमपि उपनिषदि निगदितं वर्तते। निर्विशेषः इति, परात्परः इत्यत्रापि तत्र नयं वेदः विधि यतो वाचो निवर्तन्ते अप्राप्य मनसा सह यस्यामतं तस्य मतं मतं यस्य न वेदसः अभिज्ञातं विजानतां विज्ञातम् अभिजानताम् इति मन्त्रस्यापि उदाहरणं कृतं तत्र निर्विशेषात्मनः विषये ग्रन्थकृतः। तत्र ग्रन्थकर्तुः आशयः एवं रीत्या अस्ति। निर्विशेषात्मा तु अनिर्वचनीयपदार्थः इति। अत्र एतदवगन्तव्यम् अस्माभिः, एतदालोचनीयं च। अत्र अनिर्वचनीयत्वं नाम न एतत् सदसद्भिन्नत्वं, सदसत्वानधिकरणत्वोप अनिर्वाच्यत्वमेव मिथ्यात्वमिति यत् पञ्चपादिकायां प्रतिपादितं तादृशम् अनिर्वचनीयत्वम् अत्र न अभिप्रेतं। किन्तु तो वाचो निवर्तते अप्राप्य मनसा सह इति साकल्येन आत्मनः विषये किमपि वक्तुं न शक्यते। साकल्येन नाम निर्विशेषात्मनः विषये सम्पूर्णतया ज्ञानं न भवति। यतोहि
ज्ञानविषयः भवति चेत् ज्ञानावच्छिन्न एव भवति। ज्ञानं तत्र अवच्छेदकरूपेण तिष्ठति एव। यद्वा मनः अन्तःकरणपरिणामरूपस्य ज्ञानस्यापि अवच्छेदकत्वं वा भवतु, यद्वा मनसः अवच्छेदकत्वं भवति चेत् अवच्छिन्नात्मा एव भवति, न तु निरवच्छिन्नात्मा। अतः निरवच्छिन्नात्मनः सर्वदा यदा कदापि अंतःकरणावच्छिन्नत्वं वा अंतःकरणवृत्त्यवच्छिन्नत्वं वा न शक्यते इति आशयेन अनिर्वचनीय पदार्थः सः इति तत्र निर्देशः क्रियते। तत्र उक्तमस्ति ग्रन्थे, सोऽयं विश्वातीतो अनिर्वचनीयो अचिन्त्य अचिन्त्यश्च अविज्ञेयश्च इति विशिष्य व्याख्यानाय नाधिक्रियते ततो विरम्यते इति उक्तमस्ति। अतः विश्वातीतत्वं नाम उत्तरत्र परात्परत्वम् उच्यते, तद् विश्वातीतत्वम् इति कथ्यते। अपि च अनिर्वचनीयत्वम् एतादृशं तत्र साकल्येन वक्तुं न शक्यते। अचिन्त्यशक्योपेतत्वम् अविज्ञेयत्वं च उच्यते इति तत्र विचारः प्रस्तुतः। अनन्तरं तावत् परात्परत्वमस्ति आत्मनः इति तस्मिन् विषयेपि ग्रन्थकर्ता एवं रीत्या वदति, तत्र यः परमात्मा हि स नित्यो निर्गुणः स्मृतः न लिप्यते फलैश्चापि पद्मपत्रमिवाम्भसा कर्मात्मा तत्परो योऽसौ मोक्षबन्धैः स युज्यते स सप्तदशकेनापि राशिना युज्यते पुनः इत्यत्र आत्मनः उपाधिवशात् अपि च मायावशात् इत्यपि तत्र लिखितमस्ति ग्रन्थे। मायावशात् तत्र सगुणोपेतत्वम् अवच्छिन्नरूपत्वं भवति। एतदपि वैशिष्ट्यमस्ति अत्र। छिन्नत्वमेव न केवलं, किन्तु माया नियामकत्वं च अस्ति आत्मनः इति उक्तमस्ति। अपि च उपनिषदि यः पुरुषः प्रतिपादितः स एव ब्रह्म, अपि च पुरुषरूपेण प्रतिपादितः स एव आत्मा इति च ग्रन्थकर्तुः आशयः। पुरुषशब्दस्य प्रयोगः वैदिकवाङ्मये तु ज्ञायते एव। तत्र पुरुष एवेदकं सर्वं यद्भूतं भव्यम् इति उक्तम्। पुरुषशब्देन कः कथ्यते इति चेत् तत्र ग्रन्थकर्ता वदति पुरुषः तु आत्मा एव इति कथयति। तस्यैव च परात्परस्य निर्विशेषस्य मायाबलावच्छिन्नः कियांश्चित् भागो मायी भूत्वा पुरुषो भवति इति बहु मुख्या पङ्क्तिः अस्ति तत्र। परात्परस्य निर्विशेषस्य आत्मनः किम् अस्ति तत्र मायाबलावच्छिन्नत्वम् इत्यत्र माया एव मायाबलावच्छिन्नः भवति आत्मा। तत्र किं भवति, तादृशः भागः मायी इति कथ्यते। भागो नाम अत्र तत्र अवयवः इति नार्थः। यतोहि परब्रह्मणः निरवयत्वमस्ति, भागशब्दः प्रयुक्तः तत्र, परन्तु तत्र भागः नाम अवयवः इति नार्थः इति अहं मन्ये। भागो नाम तत्र यथा आत्मा अवच्छिन्नो भवति तदा अवच्छिन्नत्वं क्रियते। अतः स एव भागः मायी इति भूत्वा पुरुषो भवति इति। मायी इति कथ्यते, नाम मायावच्छिन्नः इति। मायायाः यद्यपि प्रभुः अपि भवति आत्मा, तदवच्छिन्नोऽपि भवति आत्मा, परन्तु तस्य परात्परत्वं सर्वश्रेष्ठत्वं न त्यक्तव्यं, तत्तु तथैव अवतिष्ठते। तस्मिन् विषये तस्य अव्ययत्वम् अक्षरत्वम् एतत् सर्वमपि अस्ति। तदेव उच्यते ग्रन्थकर्तुभिः तत्र महामायाबलावच्छिन्नः सः एषः पुरुषः योगमायात्रयी भेदात् त्रयः पुरुषाः सम्भवन्ति। इतोपि एषः विशिष्टः विचारः प्रतिपादितः। मायायाः तत्र त्रयी तत्र भागत्रयमस्ति, अंशत्रयमस्ति मायायां च। तद्भेदात् किं भवति, अक्षरः अव्ययः इति भवति, अक्षरः इति भवति, क्षरः इति च भवति पुरुषः। तया लिखितमस्ति माया महामायावच्छिन्नः पुरुषः योगमायात्रयी भेदात् त्रयः पुरुषाः सम्भवन्ति, अव्ययः अक्षरः क्षरश्चेत् इति। एतद्विषये एकः एव ईश्वरः तत्र जगदात्मना परिवर्तते, तत्र अव्ययत्वेन अक्षरत्वेन क्षरत्वेन वा भवति वा इत्यत्र किं प्रमाणम्? प्रमाणमनुसृत्य वक्तव्यं खलु। मानाधिनामेय सिद्धिः इति चेत् ग्रन्थकर्ता एवं रीत्या वदति, गीतायां भगवद्गीतायां तु प्रमाणमस्ति अस्मिन् विषये। किमिति प्रमाणमस्ति इति चेत् द्वाविमौ पुरुषौ लोके क्षराक्षर एव च
क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तम पुरुषत्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्य व्यय ईश्वरः इति गीतायाम् एवम् उक्तमस्ति। तत्र द्वौ पुरुषौ लोके इत्यत्र पुरुषे द्वैविध्यं प्रदर्शितं खलु। तत्र द्वैविध्यं कीदृशं तत्र इति चेत् क्षरत्वम् अक्षरत्वं च इति अव्ययत्वमस्त्येव। अतः गीतायां पुरुषौ इति प्रयोगात् अक्षरत्वं क्षरत्वं ग्राह्यम् अव्ययत्वं तु स्वभावतया एव वर्तते पुरुषस्य इति उक्त्वा अतः एव तत्र परमात्मनः एव उत्तमपुरुषत्वन्यः परमात्मोदाहृतः इति प्रतिपादनं गीतावाक्यानुसारेण अत्र क्रियते। अपि च अन्यदपि वैशिष्ट्यमस्ति अत्र। अस्मिन् अवसरे एव मम पुरुषः आत्मा एव इति निरूपणावसरे एकं वाक्यं वदति ग्रन्थकर्ता। तत्र आलम्बनम् अव्ययं परं ब्रह्म इति वदति। तत्र निमित्तकारणम् अक्षरं परमं ब्रह्म उपादानकारणं क्षरं महद् ब्रह्म इति द्वैविध्यं करोति। महद् तत्र एषः विचारः बहु मुख्यः। किमिति चेत् परमं ब्रह्म तत्तु किं भवति अक्षरं भवति। क्षरमपि भवति वा भवति विरोधः भवति खलु। क्षरत्वं च अक्षरत्वं च परस्पर विरुद्धधर्मत्वेन भिद्यते। अतः एकस्मिन्नेव आत्मनि कथं क्षरत्वं कथम् अक्षरत्वं च इति चेत् ग्रन्थकर्ता वदति निमित्तकारणविवक्षया अक्षरत्वम् उपादानकारणविवक्षया क्षरत्वम्। एकः एव आत्मा निमित्तकारणमपि भवति उपादानमपि भवति इति ग्रन्थकर्तुः आशयः। तत्रैव उपादानकारणं निमित्तकारणं च इति आशयः। तत्र उदाहरणस्य विकारे सर को वीडियो बंद करके बोलने के लिए कहिए। क्षम्यतां कोऽपि तत्र क्लेशः जातः तान्त्रिकः क्षम्यताम्। तत्र क्षरत्वम् अक्षरत्वविरुद्धं क्षरत्वं निमित्तकारणं तत्र यदि भवन्तः वीडियो पिधाय वदन्ति तर्हि सम्यक् आयाति। भवतु। एवञ्च घटस्य कारणं मृत्पिण्डः यस्य विकारेण कार्यं भवति तदुपादानकारणं। परन्तु यः तु कर्ता वर्तते स तु निमित्तकारणम् इति कथ्यते। कुलालः निमित्तकारणम् उपादानकारणं मृत्पिण्डः घटं प्रति। तद्वत् जगतः निमित्तकारणमपि परं ब्रह्मैव उपादानकारणमपि परं ब्रह्मैव इति ग्रन्थकर्तुः आशयः। यतोहि तत्र यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति इत्यत्र तत्र विशिष्य किमपि नोक्तमस्ति। अतः कारणसामान्यमेव स्वीकर्तव्यम् इति आशयः। एवमेव जन्माद्यस्य यतः इत्यत्रापि कारणसामान्यमेव स्वीकर्तव्यमिति धिया कथम् एतद् घटते इति चेत् निमित्तकारणविवक्षया अक्षरत्वं। यतोहि कुलालः घटं करोति तत्र कुलालस्य कोऽपि परिणामः न भवति। कुलालः तथैव तिष्ठति। परन्तु मृत्पिण्डस्यैव विकारः भवति। अतः सर्वदा विकारस्तु उपादानकारणस्य निमित्तकारणस्य तु परिणामः नास्ति। अतः अक्षरत्वं निमित्तकारणविवक्षया क्षरत्वम् उपादानकारणविवक्षया। अक्षरत्वं नाम निर्विकारित्वं। ब्रह्म निमित्तकारणमिति धिया इति विवक्षया निर्विकारित्वम् अक्षरत्वं। ब्रह्म तु उपादानकारणं क्षरत्वं यतोहि विकारित्वं भवति इति एक एव आत्मा तत्र उक्तमस्ति ग्रन्थे। इति एक एव आत्मा अयमात्मा अन्यात्मना आत्मानं परिणम्य त्रिविधं रूपं धत्ते इति उक्तमस्ति। तत्र च अन्तर्यामि रूपं सूत्रात्मका इति एवं रीत्या निरूपणमस्ति।
अपि च अस्य पुरुषस्य एवं रीत्या तत्र जगत्कारणत्वविषये ग्रन्थकर्तुः एवं रीत्या आशयः अस्ति। उपादानकारणत्वं निमित्तकारणत्वम् एतद्द्वयमपि शक्यते। निर्गुणत्वं सगुणत्वं च शक्यते। अवच्छिन्नत्वरूपेण सगुणत्वं, मायाबलावच्छिन्नत्वेन सगुणत्वं, माया अनवच्छिन्नत्वेन निर्गुणत्वम् इति च ग्रन्थकर्तुः आशयः। मया तु एषः विचारः चिन्तितः। तत्र श्री शंकराचार्याणाम् अद्वैतदर्शने तावत् साक्षात् अद्वैतदर्शने तावत् निर्गुणत्वमेव तत्र तात्विकं, सगुणत्वं सगुणब्रह्मणः शबलब्रह्मणः च व्यावहारिकत्वम् इति कथ्यते। परन्तु अत्र ग्रन्थकृता यत्र कुत्रापि पारमार्थिकव्यावहारिकभेदः तत्र न निरूपितः, किन्तु समानस्थरेण निर्गुणत्वं सगुणत्वं, यतोहि निर्गुणवाक्यानि अपि वर्तन्ते सगुणवाक्यानि अपि वर्तन्ते। यत्ते रूपं कल्याणतमं तत्ते पश्यामि, यथा लोहित इत्यादि वाक्यानि वर्तन्ते। यत्ते रूपं कल्याणतमम् इति उक्तमस्ति, अतः सगुणङ्गीकर्तव्यं। तद्वदेव साक्षी चेता केवलो निर्गुणश्च इति निर्गुणवाक्यमपि अस्ति उपनिषदि, अतः समानस्तरेणैव स्वीकारः कर्तव्यः। परन्तु विरोधपरिहारः कथमिति चेत् तत्र शीर्षिकायामेव उक्तमस्ति विरोधाभास निरासः इति। विरोधाभासनिरासः, विरोधाभासस्य परिहारः कथम् इति चेत् मायाबल अनवच्छिन्नत्वेन सगुणत्वं, मायाबलावच्छिन्नत्वेन मायाबलावच्छिन्नत्वेन सगुणत्वं, मायाबल अनवच्छिन्नत्वेन निर्गुणत्वम् इति विरोधपरिहारः। तद्वदेव एकस्मिन्नेव वाक्ये यतो वायुमानि भूतानि जायन्ते इत्यत्र कारणसामान्यम् उक्तमस्ति इति कथं विरोधपरिहारः विरोधाभासपरिहारः इति चेत् भिन्न विवक्षाभेदेन वक्तव्यं। निमित्तकारणविवक्षया अक्षरत्वम्, उपादानकारणविवक्षया अक्षरत्वम् इति एषः मार्गः तत्र अनुसृतः। अपि च अन्तर्यामि रूपनिरूपणे अपरः अपि विचारः तत्र निरूप्यते। तत्र ब्रह्मा विष्णुः इन्द्रः इति त्रयो हृद्याः अन्तर्यामि रूपम् इति निबध्यते। तत्र किमुक्तमस्ति, एतदपि नूतनः विचारः एषः। अन्तर्यामि रूपेण सर्वत्र आत्मा तिष्ठति, परमात्मा तिष्ठति, हृदयान्तर्गतः इति उपनिषदि प्रतिपादितमस्ति। तत्र अंगुष्ठमात्र पुरुषः इति काटकोपनिषदि, मध्ये वामनमासीनम् इति काटकोपनिषदि उक्तमस्ति। हृदयाकाशमध्यवर्ती वर्तते इति। तत्र रूपत्रयमस्ति इति ग्रन्थकर्ता वदति। ब्रह्मणः एकं रूपं, विष्णोः अपरम्, अपि च इन्द्रस्य इति वदति। तत्र मूर्तित्रय परिकल्पना या वर्तते, ब्रह्मरुद्रशिवाः इति, तत्र तथा निरूपणं नास्ति। अत्र ब्रह्मा तथा विष्णुः इन्द्रः इति वदति। तत्र वाक्यमपि तत्र उदाहृतमस्त्येव। एवमेव तत्र एतेषां तु अन्तर्यामि रूपत्वम्, अपि च सूत्रात्मरूपत्वमपि अस्ति आत्मनः। सूत्रात्मरूपत्वम्, इन्द्रः सोमः अग्निः इति त्रयः वृष्ट्याः सूत्रात्मरूपम् इति च निगदितमस्ति। एतदपि ग्रन्थस्य अस्य वैशिष्ट्यं द्योतयति। तत्र तदनन्तरं च अन्तर्यामि रूपेण सर्वत्र आत्मा वर्तते, तमेव विदित्वा अतिमृत्युमेति नान्यः पन्था अयन विद्यते अयनाय इति सिद्धान्तः इति वदति। तत्र ज्ञानेन मोक्षः, ज्ञानेनैव बन्धनिवृत्तिः इति च ग्रन्थकर्ता एवं रीत्या सूचयति। तत्र श्रुतिमुदाहरति, तमेव विदित्वा अतिमृत्युमेति, संसारबन्धनस्य निवृत्तिस्तु आत्मनः ज्ञानेन, नान्यः पन्था विद्यते अयनाय, एदं मार्गं विहाय अन्यो मार्गो नास्ति इति एव सिद्धान्तः इति वदति। अपि च अपरः मुख्यः विचारः समन्वयः। एकः समन्वयः कृतः अत्र। किमिति चेत् एक एव अयं षोडशकलः पुरुषः, स ब्रह्मा स विष्णुः स महादेवः। अत्र त्रिमूर्तिपरिकल्पना अस्ति। एकः एव आत्मा ब्रह्मा भवति, विष्णुश्च भवति, महादेवश्च भवति इति निरूप्यते। कथम् इति चेत् त्रयाणाम् येषाम् अक्षराणाम् एकस्यैव ईश्वरस्य हृद्यन्तर्यामि रूपेण सहावस्थानात् अविनाभूतत्वेन एकत्व प्रतिपत्तेः इति वदति। तत्र एवं रीत्या निरूपणं क्रियते। हृदि हृदयाकाशे ब्रह्मापि आत्मा पुरुष शब्दवाच्यः आत्मा ब्रह्मरूपेण अपि तिष्ठति,
विष्णुरूपेणापि तिष्ठति तथा महादेवरूपेणापि शिवरूपेणापि तिष्ठति तस्मात् विष्णुपासनया शिव उपासितो भवति शिवोपासनया च विष्णुरुपासितो भवति इति ग्रन्थकर्तुः आशयः समन्वयः तत्र प्रतिपादितः तत्र केचन किं वदन्ति विष्णोः उपासना एव तत्र गरीयसी शिवस्य उपासना एव गरीयसी इति परन्तु ग्रन्थकर्तुः आशयः एवं रीत्या अस्ति हृदयाकाशे तु ब्रह्मापि वर्तते शिवः अपि वर्तते विष्णुरपि वर्तते अतः यत्र तु आत्मनः एकदेशावच्छिन्नत्वं यद्वा एक उपाध्यवच्छिन्नत्वं तत्र ऐक्यं वर्तते तत्र स्पष्टतया तद्वदति हृद्यन्तर्यामि रूपेण सहावस्थानात् अविनाभूतत्वेन एकत्व प्रतिपत्तेः इति तत्र एक उपाध्यवच्छिन्नत्वं यत्र वर्तते तत्र ऐक्यं वेदांत परिभाषायामपि अन्य संदर्भे एषा एव प्रक्रिया प्रतिपादिता का इति चेत् चिन्तयामः एवं मठाकाशः वर्तते इति चिन्तयामः मठाकाशस्य अंतर्वर्तित्वेन घटाकाशोऽपि वर्तते इति चिन्तयामः यः कोऽपि घटं स्थापितवान् मठे इति चिन्तयामः तत्र घटाकाशः मठान्तर्वर्ति तत्र घटावच्छिन्न आकाशः मठावच्छिन्न आकाशः एक एव कुतः इति चेत् तत्र उपाध्यवच्छिन्न आकाशस्य घटरूप उपाध्यवच्छिन्न आकाशस्य मठरूपोपाध्यवच्छिन्न आकाश सहावस्थानात् यत्र उपाध्यवच्छिन्न आकाशयोः एकदेशस्तत्वं यद्वा एकत्रमेव वर्तमानत्वं तत्र ऐक्यं तादात्म्यम् इत्यपि वक्तुं शक्यते ततः एव सहावस्थानात् अविनाभूतत्वेन एकत्व प्रतिपत्तेः अतः तस्मात् विष्णुपासनया शिव उपासितो भवति शिवोपासनया च विष्णुरुपासितो भवति इति ग्रन्थकर्तुः समन्वयमार्गः अत्र दरीदृश्यते अपि च अस्मिन् भागे इतोपि बहवः विचाराः तत्र निरूपिताः तत्र कालावधिः अल्पा एव वर्तते इति तत्र एवं रीत्या वेदान्तविचाराः बहु नूतनतया अपि ग्रन्थकर्ता विचारिताः सांप्रदायिक तत्र अद्वैत सिद्ध्यादि ग्रन्थानाम् अनुसारेण ये च विचारः न निरूपितः यतोः अद्वैत सिद्ध्यादि ग्रन्थेषु निर्गुणस्यैव आत्मनः पारमार्थिकत्वं सगुणस्य आत्मनः तु व्यावहारिकत्वं न्यूनसत्ताकत्वम् इत्येव प्रतिपाद्यते परन्तु अत्र ग्रन्थकर्तुः आशयः सगुणस्यापि निर्गुणस्यापि आत्मनः समानस्तरत्वेन सत्तावत्वं तत्र भेदो नास्ति इति ग्रन्थकर्तुः एकः मुख्यः विचारः अपरः मुख्यविचारः तत्र किमस्ति इति चेत् उपादानकारणत्वं निमित्तकारणत्वं च विवक्षाभेदेन वक्तुं शक्यते इति अपरः अपि विचारः निरूपितः अतः एव भेदाभेदवादे एषः वादः अन्तर्गतो भवति यः भेदाभेदवादः प्रायशः भास्कराचार्यैः प्रतिपादितः द्वैताद्वैतवादः निम्बार्काचार्येण अपि च तत्र एवं रीत्या समन्वयमार्गः यः तत्र भेदाभेदवादः द्वैताद्वैतवादः इति यत् श्रूयते तस्मिन् स्तरे अस्य वादस्य किञ्चिदिव अन्तर्भावः साक्षात् इति अहं न वदामि बहवः भेदाः वर्तन्ते परन्तु साक्षात् तत्र शिशिका देया इति चेत् कुत्र अद्वैते वा द्वैते वा विशिष्टाद्वैते वा कुत्र अस्य तु सामान्यतः अन्तर्भावः इति चेत् द्वैताद्वैतवादे यद्वा भेदाभेदवादे एव अस्य तु अन्तर्भावः भवति इति सामान्यतया वक्तुं शक्यते इतोपि विशिष्य अस्य विशिष्य नाम भवेदेव वैशिष्ट्यमपि अस्त्येव अतः एवं रीत्या ग्रन्थकर्तुः योगदानं वर्तते इति तत्र उक्त्वा अहं विरमामि विस्तरात्।